जन्म जन्म का साथ है हमारा तुम्हारा हमारा, जन्म जन्म का साथ है तुम्हारा हमारा तुम्हारा, भगवान के आगे भी नमो
वासुदेवाय नमो नमः। नमो भगवते वासुदेवाय नमो नमः। ओम नमो भगवते वासुदेवाय। हरे परमात्मने प्रणतकलेशनाशाय श्री गोविंदाय नमो नमः। ओम नमो भगवते वासुदेवाय देवकी नंदनाय च नंदगोकुलगोपकुमाराय गोविंदाय नमो नमः। ओम तदपुरुषाय विद्महे महादेवाय महापुरुषाय शाम्भुशिवाय महामृत्युंजयाय यज्ञपुरुषाय धीमहि धियो यो नः तन्नो रुद्रः प्रचोदयात्। ओम त्र्यंबकं यजामहे सुगन्धेन पुष्टिवर्धनम् उर्वारुकवीरन्धनात् मृत्योर्मुक्षीयमामृतात्। अर्पण करते जाइए जहाँ हरि ओम श्री परमात्मने नमः। विष्णु सहस्राणां स्तोत्रं महा हरि ओम। यस्मै स्मरेणमात्रे जन्म संसार बन्धनात् विमुक्ति नमस्ते विघ्नेः प्रवाहविष्णवेः नमः समस्त भूतानां महाभूतेभ्यः विद्युत्रेः अनेकरूपो भाय विष्णवे नमः विष्णवेः यत्पुण्यवाचः श्रुत्वा धर्मसेनेन पौराणिकं सन्ताः दृष्टिसान्द्रं भूभ्याभ्याभासुरः दृष्टिर्वाचः कीलेकं लोके कीलैभ्यं तत्त्वं भावात्र सत्ये कारुतमां ब्रह्मसुम्मः ओ धर्मधर्मधर्माणां सत्यं प्रबोधः कीलवन्तेन जन्म संसर्वन्धनादः विष्णुवाचः जगत्प्रो देवनाथं पुरुषोत्तमः ततो नाम सत्यं पुरुषाः सतोपितः तमेव ज्ञानात्यारुत्यानो ब्रह्मभ्यं नमः व्यापत्यात्मः यजमानस्य सेवेन्द्रः अनादिनं विष्णुः सर्वलोकान् ब्रह्मैश्वरः लोकारक्षः नित्यं सर्वलोकान् भवेयः नारायणं सर्वे धर्मलोकानां कृतेव धर्मः लोकानां ध्यानोत्यं सर्वभूताः ईशाभि सर्वधर्माणां सर्वोधिकृतः यदवत्किलपुरे आसुभूतेन्द्रं सुराः परं योगे वेदं परमं यो महात्मं परं वो महाब्रह्मा परं यः परायणः पवित्राणां पवित्रं यो वन्द्राणां च वन्द्रः दैत्यानां देवानां भूतानां योगिताः इदं सर्वाणि भूतानि व्याप्तं ब्रह्मयोगाकामनेः त्रिविधं ब्रह्मयादि पुनरेवं योगक्षेयः तस्मोकामनाः सङ्गतन्धारसौर्यः विष्णोर्नाम सूत्राणि द्रोः पावस्यामः पमः यानि भूतानि चिद्ध्यात्मः महात्मः ऋषिरेहा परिज्ञानाधान सति बोधेहा ओम विश्वेश्वरस्व कारुण्य भूतवस्व प्रभो प्रभोः ओलिगनं बोधिया भावो भगवान् भूतमानः आत्मा परमात्मा मुक्तानां परं गदेः हरिनाम साधाच्चयं भेदजोगे अक्षरं योगः योगेन योगज्ञान ध्यायेरन्ते वेदान्तं प्रहातो ऋषीश्वरः ज्ञानसेवो विमानं केशवन्तरसोत्तमः सर्वं सर्वशिवः ईशानभूतानां दिव्याः संभावो भावनो भक्तानां प्रभुजं प्रभो स्वहेयः शम्भो सवेदाद्यम पुष्पकराक्षो महास्वः अनादिविधनो दाता विधानं धातुं तुमः अभिप्रेम हरि केशवः पदमाभोजं नमः प्रभोः विश्वकर्माय मनोहेश्वरः इष्टविद्या इष्टोलियो रोधुरः आत्मा स्वातं कृष्णो लोकाक्षं नमः व्रत प्रभुत्या पद्यधामं पवित्रं मंगलानां ब्रह्मः ईशानवानं प्राणज्येष्ठं श्रीलं प्रजापतिः हिरण्यगर्भो भगवो माधवो शूदनः ईश्वरोर्वित्रिमेघावे विक्रमाकरः अमत्तमानो सर्वदाकृत्यः विद्वात्मानः शरीरं शरणं शरणार्थीनं तुण्डवजामः अहं स्वार्व्यादकं अहं प्रदर्शनः अजं सर्वे संसिद्ध सिद्धया सर्वाधिकृत्याः विशावे विहनात्मः सर्वयोगिनां संसुदाः सर्वयावसवनं सत्यासदानं सम्पति सदाः अमो पंडिताक्षमः हरिश्रवः विश्वविद्यात्रेयः तत्रो बहु शिलावः श्रियायोगिनी श्रुतिश्रवाः अविदशातमानं स्थानो हरयो हि महात्मः सर्वाङ्ग सर्वविज्ञाने उद्यते शेक्ष्यो जतुनाभः वेदं वेदाङ्ग्यो वेदाङ्ग्यो बोध इदं कवेह लोकाज्ञं पुराणक्षुं धराधं
श्रुतवादं व्योहं चतुर्श्वां चतुर्भुजं ध्यानतमोगुणं बुद्धानां गुणनां आयोगनिकायतं योगमनुसाः उपेन्द्रनामूर्धा सचेन दुर्जिताः अनेकमुद्रां सर्वेजातमां योगोमः वेदो महेन्द्र सदायोगी ब्रह्मणोः आदिन्द्रो महायोगी महासाहि महावः महारुद्रामाय वियोः महाशक्तिमाय युगेशुदेह आयुर्वासो श्रीमानवेद्यात्तः महाविद्यात्मः श्रीमहाशासो विद्यानां श्रीराम संसन्ना सदां गदेह अनिरुद्धसुनानन्दो गोविन्द गोविन्द गोविन्दां प्रगतिः अमरीचियावदंसा भुजावर्तमानं दुर्गा संप्रजावदेह अमृतवरं संध्यानां संध्यानमिश्राः अयोध्यानां सान्नं श्रुतोदात्मनं सुरारियाः गुरुर्वत्मानं सत्यं सत्यवारायणं निसोवाभिषीलमित्यानावाचस्पेनेत्रानः अग्राणिविद्यामणिः श्रीमानम्योनितं सवेरणः सतोमानस वात्मा सहस्रनाम सत्वादः आविर्नितो हरतु हनुमानं शिरं सर्वकृतम्नः अहं सर्वकृतोः वैर्निरोधनिन्दहेः सुरसारं प्रसन्नानां विक्रीतो विस्मृतो विभुः सतकर्मां सतविकृताः विकृताः सत्यानां असंख्येन अयोगं योत्मात्मा विशिष्टं श्रीकृष्णकुञ्जुकीः चिदाहं दर्शनं संघं सिद्धतेः चित्तसारणं यायेयों स्वाहेशो परमाभिमोदः परमगणो हरवर्तमानस्य विद्यानां सुदीशाग्रः सोभुजो दुर्गावाग्नि महेन्द्रो सुखो सोः नैकौर्भुव्यायोतमशीतं कथासम्मः ओजते स्वश्री दुर्गापिता कारुणं प्रमाणः यायुषास्तोषरा मन्त्रमाश्रितं स्वां विश्वस्वती श्रुतिः अमृताशवासदोयं भानो सदविन्दो वैश्वरा सुरेश्वरः औषधं जगनं सीतो सत्यधर्मं पावनक्रमः पूर्णमभ्यभवन्मनानं प्रवणं माभवन्मः कामाकान्तं कामकान्तकहमं कामभं रोह युगादिव्यां युगो देवको अहं महास्नः आदेशवाभ्यां सवेदं सातदेवीनां नित्यतिः देशो युधिष्ठिरः विजेतं स्कन्देन सुवोषः लोकापोदितः विजायिनं महेवी श्रीधरः अयोध्यां प्राणं घ्राणो माय वाङ्गा अवन्देर्विष्णानं प्रामत्वः तेचित्यः स्कन्दिसुन्दरोति वियावतो वायुवानः वासुदेवाभिधानो कृतिवापुन्दरः अशोकज्ञानं स्नानं सुहासवेदनेनः अनोक्तो रूलं संजानं सान्देवश्री जन्मः पदमायो विज्ञानं विवादं सरेरितः महाश्यां ज्ञानं महात्मं ध्यानदुर्धः अतो सुरोविशानं यज्ञ संयज्ञोरिवः सर्वलक्षणं क्षीणं सत्यज्ञानं सुन्याः विक्रोधोर्जो नौधंसः महीनं महाभागो वेगवानं विहितानं संगः यद्वावोक्तं देवं श्रीब्रह्मं परमेशं करणं कर्मं कर्मविक्रम धर्मं गृह ऐसावो विशालानं शिवानं जानं ध्रुवः प्रतिग्रवादिष्टं ध्रुवानं श्रीतं चेक्षणः रामोऽभिरामोर्जो मार्गो योमो अयोनन्यन्नः वीरसत्यवादं देशानां धर्माधर्मितमः वैकुण्ठमुसाभानो पावनं परमं पितोः हिरण्यगर्भस्या तत्त्वोर्वादो आयुरोऽसंचयः ततो सुदर्शनं कालं परमेश्वरे परिग्रहः उदरसद्गुरो रक्षणोयाः दुष्टं दक्षिणः विस्तारमुस्तारक्षणो मात्रं विद्वयन्मः अनार्थोरनर्थोरमहाकोशो महाभागो महाधम् अग्निर्वीर्याणः ईश्वर्या भूतवरूपो महामुखः न छत्रदेशविक्षणीय झमं दाक्षामा समीयनः यज्ञायज्ञचाचरितं विद्यासत्यं सुन्दाग्रेह सर्वधर्षे युक्तवानां सर्वतो ज्ञानोक्तिवाः सुवदसुखं सुवक्षं सुगतं सुखं सुतः मनोहरं विकृतो वीर बाहुगणः श्यामनाद्यपुनः सुखोल्लासे नैकाजां नैकल्कृतः वत्सलो वत्सलो वत्सिः रब्धगर्भोधनेश्वरः धर्मगोधनसगं धर्मीणः सत्यनां आदित्यानां द्वारं बुधाय